अथ श्रीमाहेश्वरतन्त्रे एकपञ्चाशत्तमम् पटलम् शिवोवाच अथान्यत्ते प्रवक्ष्यामि प्रकारम् शृणुसुन्दरी यस्य श्रवणमात्रेण जायते भावना शुभा भूमयो दशते प्रोक्ता मया च वरवर्णिनी पंचमी शयनी आख्या तस्याम शेते निशास्वपी स्फूर्जदरत्न मयूख चित्र विलसत स्वर्णाच्छ दंडो धृतो भ्राजन परिलसत दिव्यो पधानै सुखे फूर्जदेकमुक्तिकमि भ्राजत्पटी प्रभृते मन प्रमोद सुमन सौरभ्य संभा तलसुखास्पदे तल्प परल मुक्ता हंसीतूलचितैः स्फुरन्मणिगण प्रोच्चैः प्रदीपोज्ज्वले परया विलासविविध क्रीडारसव्यग्रया रात्रौ निर्भरमन्मथोत्सवसुखम् श्वेते रसात्मा प्रभुः वीणामृदङ्गमधुरध्वनिगीतनादैः क्रीडागृहम् च परितः परिवृत्तमानाः सख्यः प्रियम् परिचरन्ति निशावसाने प्राणप्रियेष परिबोधनकर्म दक्षाः कनकाङ्गी मञ्जुमुखी ಕಲಕಂಠೀಸ್ತನಾ ಆನಂದವಲ್ೀ ವೃಂದ ಮಿತ್ರ ಚಿತ್ರವಸ್ತ್ರ ವಿಚಿತ್ರಂಗೀ ಚಂದ್ರಘಂಟಾ ಬಿರೀ ಮಂಜುಮೋದಾಧುಮುಖಿ ರತ್ನದಂತೀ ಮದಾ ಲಾವಣ್ಯಲಹರೀ ಲೀಲಾವತಿ ಲಾವಣ್ಯಮಂಥರ ललिताङ्गी कामवती पुष्पिणी पुष्पदन्तिका हसन्तिका हंसगतिः पुष्पवेणी मरुल्लता मुदिता मोदिनी श्यामा तथा मुक्तावलीरतिः हारिणी हरिणी हंसी बिहंसी हंसकुण्डला अरुणाङ्गी रङ्गरङ्गा रसरंगा कुमुवती कुंकुमांगी आनंद मंजरी मंद्रा पद्मवृंदा पद्मवृन्दा ज्वलन्तिका कुंददंती रत्नकला जयिनी स्वर्णखला पुलिंदिनी हेमवर्णा हरिणाक्षीरतिप्रिया पद्मकोशाभिङ्गरा वा गायनी मदमन्थरा एकषष्ठिमिताः सख्यो नियुक्ता बोधकर्मणि प्रातः प्रोत्थितमायतादिकमलप्रोत्तम्भितभ्रूलतम् जृम्भा मञ्जुमुखारविन्दविलसद् बिम्बाधरोऽद्यस्मितम् निद्रान्ता घूर्णमानम् समधिगतसखी बृन्दमालोकयन्तम् दृष्ट्या मुकुल मुकुलसक्षोभया निस्तुलाङ्गम् स्फूर्जत्काञ्चन मण्डितामलमणि प्रोद्भासिते पात्रके श्रीमन्मङ्गलवस्तुनिप्रविलसत् श्रीरत्नदीपैः शुभैः सख्यस्ता मृदुमञ्जुकङ्कणरणत्कारान् समातन्विताः कान्ताः कान्तमनङ्गकोटिरुचिरम् नीराजयन्ति प्रियम् तदनु तदनुझटिति रागादागता व्यादधत् व्यादधत्तर्पणम् च प्रियसुभगमुखाब्जम् दर्शनीयम् तवेदम् असितकणकृतश्री रम्यमालोकयेति लादिनी निहितरत्नपादुके पादपङ्कजयुगे निधाय च रत्नपीठमुपसाद्य सुन्दरम् दन्तधावनविधिं करोति सः दन्तधावनविधानयोजिते सुरसेति विश्रुते मन्दिणी धृतवती शुभम् जलम् हस्तवस्त्रममलम् तथेतरा ततो लविङ्गकर्पूरचूर्णैलापूगमिश्रितम् उपतिष्ठति सत्पात्रे धृत्वा मदनमेखला ताम्बूलमास्वाद्यततः प्रसन्नः सखी सखीजनप्रार्थनयाति कामम् आरुह्य रत्नोज्ज्वलपादुके द्वे स्नानगृहस्याभिमुखः प्रयाति रत्नमौक्तिकवितानमण्डितम् धूपितम् स्वगरुधूमराजिभिः कल्पवृक्षकुसुमालिसौरभोद्भ्रान्त भृङ्गमुखरीकृताम्बरम् सज्ज सर्वपरिचारिकागणम् नृत्यमानबहुनर्तकीगणम् उल्लसद्बिविधवाद्यगायनोज्जृम्भित प्रतिनिनादमञ्जुलम् स्तम्भलग्नमणिपुत्रिकागणम् स्नानमण्डपमुपेत्य भास्वरम् रत्नपीठमुपनीयदर्शितम् भामया समधितिष्ठति प्रभुः उत्तार्यभूषणकलापमथो मनोज्ञम् तत्तत् प्रियाकरयुगान्युपलम्भयित्वा नीराजितः स्वप्रमदोत्तमभूषणोद्यत् कान्तिच्छटाभिरिव दीपशतैर्विभाति यक्षकर्दमकाश्मीर रजनीचूर्णमिश्रितैः उद्वर्तनं चकारेला गन्धद्रव्यैर्मनोहरैः आनीय मणिपात्रस्थम् गन्धतैलम् मनोजव करोत्यभ्यङ्गमङ्गेषु स्वभाव सुरभिस्वपि मुक्तारत्नविचित्र हेमकलशैरापीड्यमानैः शरत्

बलगुनादाबिहंग संगमाला स्मरानंदा विश्वानंदा सुकुंडला तेजोवती है हे तरुणी हेम एता तरुणीतपनावदेध्यत प्रोक्ता द्वादशस्नानकर्मण गोफेन स्वच्छ शुचिना वाससाङ्गम् सुकुण्डला प्रिया प्रोच्छयत्यति कोमलम् स्नानबासः परित्यज्य तेजोभत्या निवेदितम् काश्मीररागरुचिरम् कटिवस्त्रम् विभर्त्यसौ। पादुकायुगमारुह्य मंदम पर प्रभु भूषा मंडप रत्नराजित प्रियानराजितुवर्णकुट्टिमे स्फूर्जदंशु निवहैस्तोर्धक्रचापरचनाचिता मंडपे स्फटिकपीठमाश्रित केशवलि कंकति का मुखे न संशोध्यम ललिता प्रिय निर्दग्ध कालागरुधूपूप सुवासयत्यत्र सरोजगंधा सिन्दूरपूरारुणिमानमुच्चैर्बहन् महोष्णीशमनङ्गरेखा प्रान्तेषु मुक्ता गुणगुम्फितम् तदा व्यापारयामास तदुत्तमाङ्गे सुवर्णरचितम् प्रान्तम् मुक्ताजालपरिष्कृतम् पद्मरागम् मध्य मुष्णीशाग्रे मुष्णीषाग्रे बबन्धसा अनेकमुक्ता मणिराजमाने निजेच्छया स्वीकृतहंसकुण्डले तडित्प्रभा पुञ्जमिबोद्भमन्ति भरणी चकार नवरत्नमयीम् मालाम् ग्रैवेयाभरणम् तथा हृदम्बुजे लम्बमानम् चतुष्काभरणम् तथा बाहोः केयूरयुगलम् कटकाङ्गदमुद्रिकाः उन्मिषद्रत्नरचितम् काञ्चीसूत्रम् महद्धनम् निर्यद्भूषांशुनिचयैः किर्मीरितमिवोत्तमम् निःश्वासहारि श्वेतं श्वेतम् स्निग्धमनोहरम् नवीनजलदस्निग्धमुत्तरीयम् सुशोभनम् अनर्घ्यमौक्तिकमणिभ्राजत् प्रान्तचतुष्टयम् अनेक दिव्याभरणे प्रियतम से ही मुपे शृंगार इति सज्जित श्रृंगारो गायद्दी पृत सखी बृंदहस्तर्भोगूमि प्रयाति सह पाकशाला स्वधिकृता ललिताङ्गादिकाः प्रियाः तिष्ठन्ति यत्र सुभगाः किशोराकृतयः शतम् स्वर्णपीठम् समास्थाय तिष्ठति पुरुषोत्तमः सौवर्णविमलम् पात्रम् साधारमतिविस्तृतम् परितस्तस्य सौवर्णपात्राणाम् च सहस्रकम् स्थाप्यन्ते तेषु ते भोगाः स्निग्धा हृद्याः पृथग्विधाः जातिकोरकपुञ्जबिभ्रमकरम् स्वन्नम् चमव्यस्थितम् वामे स्याढकमुद्गमोदनमथो ज्यम् घृतम् माहिषम् सूपापूप हयङ्गवीन विलसत्पक्वान्नरम्भाफलैर्मुक्ता शिखरणी दध्यक्तमाशान्नकैः बह्ष्णशर्करयुतम् मणिपात्रसंस्थम् दुग्धम् च पायसमथो घृतशर्क रक्तम् पूर्णेन्दुचन्द्रकचितम् मधुराम्लतिक्त नानारसाम्ररस माक्षिकगोस्तनीकम् कूष्माण्डवृन्ताकपटोलबिम्बी शिम्बी सुकौशातकि सूरणाद्यैः मृद्वग्नितापेन सुपाचितैर्युतम् हिङ्वामरीचादिसुवासितैर्भृशम् चतुर्विधानम् परिवेष्यमाण मानन्दमानन्दमयोऽपि प्रियाह समस्ता अपितु तो समतास्यो बुभुजुहु स्वपात्रे भोजनांते तत कृष्णं मणिपीठे तु दक्षिणे शुद्धांगी स्वर्णभिंगार स्वर्णभंगारजलनाचमनम ददौ स्नेहापनोदनार्थाय गन्धचूर्णम् शुभम् ददौ दन्तकाष्ठम् च कर्पूर शशाङ्कशकलास्तथा गण्डूषाचमनीयान्ते केसराङ्गी तु बीटिकाम् पादुकायुगमारुह्य पञ्चवाद्यपुरःसरम् पीठान्तर्गतम् कृष्णम् परमानंद विग्रह स्वामी प्रमुखा सर्वा मुक्ताकिचिचतुरश्रशुवर्ण पात्रे दूर्वादिप्रभृति मंगलिकोपचारे आरोप स्थिरशिख शुभरत्दीपैर् नीराजयन्ति निजनाथमकामकामम् श्रृङ्गारहास्योद्भुतमोदमानः प्रियानुरोधेन ततः परेशः विश्रम्य तत्रैव मुहूर्तमात्रम् प्रयाति भूमिम् शयनीयसञ्ज्ञाम् मृदुवाद्यादिगीतेन गीयमानः प्रियाजनेहि चित्रया बीजितः शेते मृदुव्यजनहस्तया सुप्तोत्थितः परिजनैः सह नृत्यभूमौ सिंहासने विमलरत्नमयूखचित्रे स्थित्वा प्रिया पश्यन् पश्यन्स्तुतोष यदपि स्वयमेव तोषः अखण्डितशरच्चन्द्रस्मयापाहारिमण्डलम् मिहिलाच्छत्रमाधत्त रत्नदण्डारुचोज्ज्वलम् व्यजनम् पादुके चारु चाम दर्पणादिकं दधाना परिसेवन्ते पूर्वोद्दिष्टा परात्परम् ततो विम प्रवर ना चित्रध्वज महत् सखी सहस्रैरास्थाय गतच्चांद्रमस बनम कदाचित् पुष्पदन्तगे कदाचिदानन्दवने हेमकूटेऽपि करिचित् कदाचित् तारकूटाख्ये गारुडे नीलपर्वते कदाचित् पुष्परागाद्रौ माणिक्याद्रावपि क्वचित् मन्दारविपिने क्वापि पारिजातबनान्तरे हरिचंदनकोद्या क्वचित महामुक्ता महामुक्तावने क्वापि प्रवालोद्यान बने क्वचित कल्पद्रुकानने अनेक विधलीला भी क्रीडते पुरुषोत्तमः ततश्चान्द्रमसादेत्य विमानेना महौजसा महाद्वारपुरोवर्ति मण्डपेऽपि स्थितः क्षणः चतुःषष्टिमहास्तम्भाम् मूलभूमिम् समाश्रितः रत्नसिंहासनगतम् तदैवेच्छा स्वामिनी स्वामिनि प्रमुखाः कृष्णम् प्रार्थयामासुरुत्सुकाः तत्तु सर्वम् मया प्रोक्तम् पुरा ते वरवर्णिनि अतः परम् प्रवक्ष्यामि शृणुष्वैकाग्रमानसा यथानेन प्रकारेण प्रियाः परिचरन्ति तम् तथा काग्रवामी सवनाष नीराजनस्त्र गंधमाल्य विभूषण शयनासनताबूल सख्य पिचरिताषस्रख्याताचर ष्सहस्राणी कृष्ण कृष्णस्य परिचर्यापराणि स्वामिन्याः षट्सहस्राणि वर्तन्ते परिकर्मणि तासाम् यूथानि देवेशि चत्वारिंशन्मितानि हि तासाम् सौधानि दिव्यानि सहस्राणीति द्वादश एकैकं योजनार्थे नायामविस्तारसंयुतम् एकैकस्याः प्रियायास्तु मन्दिरे मन्दिरे प्रिये शतम् शतम् प्रवर्तन्ते सेवार्थम् परिचारिकाः प्रिया सौध बहिर्भागे तत्क्रमेणैव भामिनी परिचारिका वर्गसमम् मन्दिराणि पृथक् पृथक् योजनार्धप्रमाणेन किञ्चिदप्यधिकेन च विस्तारयामयुक्तानि त्रिभौमानि द्युमन्ति च प्रियासौधानि दिव्यानि नानावर्णाकृतीनि च चन्द्रामृतोद्गारवन्ति चन्द्रकान्तोद्भवानि तु कानि कृष्णानि रक्तानि कृष्णरक्तानि कान्यपि कानिचिद् रक्तकृष्णानि श्वेतरक्तानि कानिचित् श्वेतानि चैव रक्तानि रक्तेतानि कान्यपि एवम् धूम्राणि कृष्णानि धूम्रकृष्णानि कानिचित् कृष्णधूम्राणि देवेशि सर्वसौधेष्वयम् क्रमः एकैकमन्दिरे देवि मज्जनागारमायतम् नानोपकरणैर्युक्तम् दिव्यरत्नबितानकम् भूषागृहम् तथैकत्र महाकुट्टिममण्डपम् भूषागृहस्य पूर्वे तु गन्धालेपस्य मन्दिरम् नानागन्धविभेदादिसमृद्धम् बहुयुक्तिकम् महानसन्तु देवेशि वर्तते बह्निकोणगम् ईशान्येतु सभासद्म दिव्यासनविराजितम् एवम् कृष्णप्रियासौध तवानगे द्रवीभूतरसः कृष्णः प्रियाभावात्मकस्तु यः आविर्भूय प्रियावृन्दैः क्रीडते प्रति मंदिरम् स्वामिनी मंदिरे पीछो घनी भूतस्तु के बलम् न श्वामिनी बिना कृष्णा न श्वामिनी कृष्णम् बिना न तिष्ठति क्षणम् देवी यन्यथा लुप्यते रसो अत्रये मनयो मुक्ता कुसुमानी लतांग्रिपा विद्रुमस्वर्णरजत नानाभेदाश्च धातवः सूर्याचन्द्रमसौ देवि पशुपक्षिसमीरणाः भक्ष्यभोज्य लेय्यचोष्य पेयभेदाह्यनेकषः भोक्तृभोग्यविभागश्च ज्ञात्रिज्ञेयादिकम् तथा रस एवेति विज्ञाय नो मुहि हति कदाचन न काल गणना तत्र वर्तते परमेश्वरी न सूर्य चंद्र ताराणा उदयास्तादिकं भवेत् उदयास्तादि भावाश्च तथापि लीला समय भेदार्थमेबं जानीहि पार्वती एतन्मयोदितम् साध्वि त्वया सम्यक् श्रुतम् किल नो वाच्यम् कस्यचिद्देवि सर्वोपनिषदाम्रहः एतन्माहेश्वरम् तन्त्रम् सर्वतन्त्रोत्तमोत्तमम् रसनिर्णयसम्पन्नम् समाधूयच्छ्रुतम् मया मया प्रकटितम् तेद्य पुत्रयोरपि गोपितम् वासना एव तुष्यन्ति श्रुत्वा साध्वीम् कथामि माम् अल्पाः कूपा विवर्धन्ते ज्योत्स्नया किम् समुद्रवत् हरिणा एव तुष्यन्ति गानम् श्रुत्वा न गर्धवाः तस्मात्परीक्ष्य वक्तव्यम् सहसानो प्रकाशयेत्, श्रद्धा धानाय शांताय, कुलीनाय महेश्वरी, विनीताय कृतज्ञाय, क्रियाशुद्धाय दीयतम्, श्रद्धा भक्ति बिनाय, दुरात्मने, गुरु भक्ति बिनाय, हेतुबाधरतायच, चित्ताय. विपरीतार्थवादिने वृथार्थैक प्रवृत्ताय वेदशास्त्रार्थमानिने दाम्भिकायाति दुष्टाय विषयाक्रांत चेतसे नो सर्वथा देवी तंत्रार्थः परमाद्भुतः तन्नास्ति त्रिषु यद्दत्त्वाप्यजृणीभवेत् प्रभोर्देवस्य सर्वस्वम् मयेदम् ते प्रकाशितम् अतः परम् तु देवेशि ज्ञातव्यम् नावशिष्यते तस्मादिदम् सुविज्ञाय रहस्यम् कृष्णयोषिताम् स्वयमेव परानन्दनिमग्ना भव सुन्दरी अतः परम् तु देवेशि पृष्टव्यम् नैव किञ्चन नित्यं ध्यायामि यच्चित्ते तदेतत् निवेदितम् इत्युक्त्वा च तदा शम्भुस्तूष्णीम् भूत्वा च संस्थितः वर्णमानमहालीलासमुद्रे मन आदधे स्तिमितोर्मिरिबाम्भोधिः कुलकांग सुोचन बभूव देंदेश कृपा सिंधुरमांदसंदोह वीक्ष वीक्ष्य सर्वोपचार विधि पूजयामास पार्वती दंडवत प्रणनामिषा कृतास्मीति तुष्टाव शङ्करम् भूय कृपानिधिमनुत्तमम् त्वम् देव उपदेष्टा गुरुः स्वयम् त्वयि भक्तिवतामेव मन्त्रयन्त्रादिसिध्यतु इत्युक्त्वा पार्वती चित्ते लीलामाधाय वर्णिताम् अवाप हर्षाश्रुपुलकाङ्किता इति श्रीमन्माहेश्वरतन्त्रे उत्तरखण्डे शिवोमासंवादे एकपञ्चाशत्तमम् पटलम् आदितः श्लोकानाम् समष्ट्यङ्काः षष्ट्युत्तरत्रिसहस्राणि समाप्तमिदम् माहेश्वरम् तन्त्रम् हरि ओम् तत्सत् श्रीगुरुभ्यो नमः हरिः ओ